वक्रतुंड महाकाय सूर्यकोटी समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. श्री गणपती अथर्वशीर्ष. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तैलेमेष्यति सर्वं जगदिदं ते प्रत्ययति. त्वं भूमिरानीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तो मनुस्वरूपं. गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च अन्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धि सैषा गणेशविद्या गणकऋषि निःसृद्गायत्री छन्दः गणपतिर्देवता. ओम गण गणपते नमः. ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासकं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् अविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायते नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. एतदशर्वशीर्षयोदिते स ब्रह्मभूयाय कल्पते स सर्वथा सुखमेधते स सर्वविघ्नेन बाध्यते स पञ्चमहापापात् प्रमुच्यते. सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति. सायं प्रातो प्रयुञ्जानो अपापो भवति सर्वत्र धियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति. इदमथर्वशिष्यं शिष्याय देयं यो यदि मोहात् दास्यति स पापीयान् भवति. सहस्रवर्तनाद यं यं कामदितेतं तमनेन साधयेत् अनेन गणपतिमिषति स वाग्मी भवति. चतुर्थ्यामनशनं जपसि स विद्यावान् भवति. इत्यर्थवर्ण्यं वाक्यं विद्यात् न बिभेति कदाचिनेति. यो दुर्वाङ्कुरेजति स वैश्रवणोपमो भवति. यो लाजर्यजति स यशोवान् भवति. स मेघावान् भवति सर्वविद् भवति. य एवं वेद इत्युपनिषत् सः सहनावतु सह नौ भुनक्तु सह वीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे. ओम शांति शांति शांति.